हरि ओं नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 34तमं दिनम्। अस्तु, इदानीम् अग्रे चलामः। तृतीयं सूत्रं पश्यामः। तत्र निपात एकाजनाङ् इति सूत्रम्। तत्र निपातः स्मर्यते इति मन्ये। अत्र चादियो सत्त्वे इति अस्माभिः पठितं पूर्वम्। यत्र यत्र अत्र चादिगणे विद्यमानानां शब्दानां निपातसंज्ञा भवति, यत्र तेषाम् अर्थः असत्त्वम् इत्यस्मिन् अर्थे यत्र भवति तत्र निपातसंज्ञा भवति इति दृष्टम्। यदि न स्मर्यते पुनः एकवारं तत्र पूर्वं गत्वा पश्यन्तु। तत्र चादियो असत्त्वे इत्यनेन निपातसंज्ञा भवति। अत्र एकमेव सूत्रम् अत्रापि नास्ति, अत्रापि बहूनि सूत्राणि सन्ति। तेषु कानिचन सूत्राणि अस्माभिः दृष्टानि। यत्र चादियो असत्त्वे प्रादयः एवं कानिचन सूत्राणि तत्र अस्माभिः दृष्टानि। तैः तत्र निपातसंज्ञा भवति। अतः अत्र निपात एकाजनाङ् इत्यत्र निपातः इति संज्ञा अस्ति। सा संज्ञा अत्र चादियो सत्त्वे तथा प्रादयः एतैः सूत्रैः विधीयमाना संज्ञा स। अग्रे एकाच् इति अस्ति। तत्र कः अर्थः? एकः एव अच्वर्णः यस्य सः इति बहुव्रीहि समासः। इत्युक्ते यस्य शब्दरूपस्य अथवा यस्मिन् शब्दरूपे एकः एव अच्वर्णः अस्ति, सः शब्दः अथवा तत् शब्दरूपम् एकाच् इति उच्यते। पुनः तत्र अनाङ् इत्यत्र कः अर्थः इति चेत् तत्र न आङ् इत्युक्ते आङ् इति अत्र प्रादिं वयं दृष्टवन्तः। अत्र आङ् विहाय इति अर्थः। अनाङ् इत्यनेन आङ् विहाय। अतः सूत्रस्य कः अर्थः इति चेत् यदा निपाताः एकाच् भवन्ति अथवा यदा निपाताः एकाचः भवन्ति ते निपाताः प्रगृह्य संज्ञकाः भवन्ति इति अर्थः। अत्र चादिगणे तथा अन्यत्र प्रादिगणे विद्यमानानां निपातसंज्ञा भवति। तत्र यत्र यत्र अथवा येषु निपातेषु एकः एव अच्वर्णः भवति ते निपाताः तत्र प्रगृह्य संज्ञकाः भवन्ति। अत्र अनाङ् विहाय अत्र आङ् इति प्रादिगणे विद्यमानः कश्चन शब्दः। प्रापरा इत्यत्र आङ् इत्यपि तत्र भवति। आङ् इत्यत्र अपि एकः एव अच्वर्णः वर्तते, आ इति। अर्थात् तद्विहाय अत्र आङ् इत्येतत् विहाय अन्यत्र यत्र यत्र निपातेषु एकः एव अच्वर्णः भवति ते निपाताः सर्वे अपि प्रगृह्य संज्ञकाः भवन्ति इति अर्थः। अत्र उदाहरणं पश्यामः। अत्र निपाताः चेत् तत्र प्रायशः बहवः निपाताः सन्ति। अत्र अ आ इ एवं निपाताः भवितुम् अर्हन्ति। आ आ इ ई उ उ एवं निपाताः भवन्ति। यत्र एते निपाताः वाक्ये भवन्ति तदानीं तत्र प्रगृह्य संज्ञया तत्र प्रकृतिभावः भवति। अत्र किमर्थम् एते निपाताः भवन्ति? प्रायशः भावप्रकाशार्थं तत्र एते निपाताः भवन्ति। जस्ट टू एक्सप्रेस सम these words are actually generally used to express something. A u evam, or it may be sometimes the fillers in the it may be fillers in the sentence sometimes. So in those cases these fillers are these intermediate expression making words. They cannot be joined, they cannot take part in any sandhi. They stay as it is, and so we call them as prakriti bhava. अत्र प्रश्नः अस्ति, अत्र अनुवृत्तिः न भवति वा? यथा ईद् ऊद् एत् न अनुवृत्तिः न भवति अत्र। अस्तु, इदानीम् अनाङ् अत्र आङ् विहाय अन्यत्र
अत्र उदाहरणमेकं पश्यामः। अत्र आ प्लस् अगच्छत् इत्यत्र आङ् वर्तते। अत्र आङ् तु एकाच् निपातः वर्तते, परन्तु अत्र अनाङ् अस्ति इति कारणेन तत्र सन्धिः न भवति। क्षम्यतां, तत्र प्रकृतिभावः न भवति, अतः सन्धिः अवश्यं भवति, तेन आगच्छत् इति रूपं भवति। यदि अत्र अनाङ् इति सूत्रे नास्ति, अत्रापि किम् अभविष्यत्, अगच्छत् इत्येवं रूपं स्यात्। अतः अत्र अनाङ् इत्यस्य आवश्यकता वर्तते। अत्र उदाहरणानि कानिचन पश्यामः। अत्र इ इन्द्रः, उ उमेशः, एवं तत्र वाक्यानि दृश्यन्ते। तत्र कः अर्थः इ उ, जस्ट् इट्स् अ वे टु एक्स्प्रेस् द सम् भाव। अत्र ओत् इति एकं सूत्रम्। अत्र पूर्वं किम् उक्तं, निपात एकाचनाङ् इत्यनेन यत्र एकाचः निपाताः प्रगृह्य संज्ञकाः भवन्ति इति दृष्टम्। तद्वदेव यत्र यत्र निपाताः ओकारान्तः भवन्ति, ते निपाताः अपि प्रगृह्य संज्ञकाः भवन्ति इति अस्मिन् सूत्रे उच्यते। अत्र ओत् इत्यनेन ओकारान्ताः निपाताः अपि प्रगृह्याः भवन्ति इति अर्थः। अत्र उदाहरणं पुनः अत्र केचन निपाताः सन्ति। ओ, अहो, हो, आहो, उताहो, नो, अथो. So all these nipatas generally used to express some expressions, some bhava. So इदानीं तत्र उदाहरणम् अहो ईशाः इत्यत्र पश्यामः चेत् तत्र अहो तत्र ओकारः वर्तते। अहो इति निपातः, ओकारान्तः निपातः, अतः प्रगृह्यसंज्ञा भवति। पुनः प्लुतप्रगृह्य आचनित्यम् इत्यनेन तत्र प्रकृतिभावः भवति, तेन सन्धिनिषेधः भवति। अतः अहो ईशाः तत्र सन्धिः न भवति। सरलं सूत्रम्, अत्र विशेषः कोऽपि नास्ति। तद्वदेव अग्रे सम्बुद्धौ शाकल्यस्य एतावनार्षे अत्र पश्यामः चेत् सम्बुद्धौ अत्र सम्बोधना एकवचनरूपे अत्र सम्बुद्धिः इति पुनः काचित् संज्ञा वर्तते। इदानीं तद् न स्पृशामः। अत्र किम् उच्यते, सम्बोधनारूपस्य एकवचनरूपं यत्र दृश्यते तत्र इति अर्थः। अत्र सम्बोधनरूपत्रयं भवति खलु। उदाहरणं राम, रामौ, रामाः इति। तत्र एकवचनं रूपं यद्भवति तस्य सम्बुद्धिः इति संज्ञा भवति। अतः सम्बुद्धौ इत्यनेन सम्बोधने यत्र एकवचनं भवति तद् रूपं तस्मिन् रूपे इति अर्थः सम्बुद्धौ इत्यनेन। पुनः शाकल्यस्य, अत्र शाकल्यः इति कश्चन वैयाकरणः। पुनः तत्र इतौ शाकल्यस्य एतौ अनार्षे, अतः इतौ इत्युक्ते इति शब्दे इति अर्थः। पुनः तत्र अनार्षे इत्यनेन आर्षे इत्यनेन ऋषिप्रयोगः, अनार्षे इत्युक्ते लोकप्रयोगः। अतः अवैदिकप्रयोगे, अतः लोके इति अर्थः। यत्र यत्र सम्बोधन एकवचनरूपम् इति शब्दपरे भवति लोकप्रयोगेषु, तत्र सर्वत्र सम्बुद्धेः प्रगृह्य संज्ञा भवति इति अत्र अर्थः। अत्र शाकल्यस्य इत्यनेन वैयाकरणनाम वर्तते इति कारणेन तत्र विकल्पेन अयं नियमः प्रवर्तते इति अर्थः। यत्र यत्र वैयाकरणनाम भवति तत् कार्यं वैकल्पिकम् इति ज्ञातम् अस्माभिः पूर्वं। तथा अत्र उदाहरणमेकं पश्यामः। अत्र धेनो इति इत्यत्र पश्यामः चेत् अत्र धेनो इति इत्यत्र धेनो इति सम्बोधनारूपं प्रथम क्षम्यताम् एकवचनान्तं रूपं धेनो इति। ततः परम् इति शब्दः वर्तते। तदानीं तत्र धेनो इत्यस्य प्रगृह्य संज्ञा भवति, अतः तत्र सन्धिः न भवति। परन्तु प्रगृह्य संज्ञा विकल्पेन भवति। अत्र शाकल्यस्य अस्ति इति कारणेन
विकल्पेन तत्र प्रगृह्यसंज्ञा भवति. यत्र प्रगृह्यसंज्ञा भवति तत्र प्रकृतिभावः भवति. तेन धेनो इति रूपम्. यत्र प्रगृह्यसंज्ञा न भवति तत्र सन्धिः भवति. तेन अत्र अवादेशः भवति. अत्र यान्तावान्तादेशसन्धिः भवति. तत्र अवादेशः भवति. तेन धेनविति इति रूपम्. पुनः एतद् अस्माभिः न दृष्टम् एतावत्पर्यन्तं, परन्तु प्रायशः यदि पूर्वेषु स्तरेषु लोपम् अत्र यान्तावान्तादेशसन्धौ यकारस्य तथा वकारस्य च विकल्पेन लोपः भवति इति अस्माभिः पूर्वं दृष्टमिति भवन्तः स्मरन्ति इति अहं चिन्तयामि. तथा पश्यामः चेत् धेनविति इत्यत्र वकारस्य लोपः विकल्पेन भवितुमर्हति. तेन धेन इति स्यात्. अत्र देव इति न, अत्र धेन इति स्यात्. अत्र क्षम्यताम्, अत्र वकारः न भवति, नकारः भवति. धेन इति रूपं तत्र भवति. एवं तत्र रूपत्रयं तद् भवितुमर्हति. परन्तु अत्र एतत् अत्र वकारस्य वा यकारस्य वा लोपः कथं भवति इति अस्माभिः न दृष्टं. तत्तु वयं व्यञ्जनसन्धिप्रकरणे वयं पश्यामः. परन्तु इदानीम् अत्र सन्धिज्ञानम् अस्ति इति कारणेन मया अत्र 3 रूपाणि लिखितानि. तत्र धेनो इति यदि प्रगृह्यसंज्ञा भवति चेत् धेनो इति, प्रगृह्यसंज्ञा न भवति चेत् तत्र धेनविति अवादेशः. पुनः अवादेशे वकारस्य लोपः विकल्पेन भवति. तेन धेन इति एवम् अपरमपि रूपं भवति. आहत्य 3 रूपाणि तत्र भवन्ति. पुनः विष्णु इति इत्यत्रापि प्रगृह्यसंज्ञायां सन्धि अभावे तत्र विष्णु इति रूपं. पुनः प्रगृह्यस्य अभावे तत्र आवादेशे कृते विष्णाविति इति रूपं. पुनः आवादेशस्य विकल्पेन वकारलोपे तत्र विष्ण इति रूपम्. एवम् अत्रापि 3 रूपाणि भवन्ति. You said Vishnaviti, but it's put as Vishnaviti, which is correct. Maybe I heard it wrong. अवादेशः भवति. आवादेशः नास्ति, अवादेशः. So it is only Vishnaviti. विष्णुविति. आम्. Oh, thank you. अस्तु. निपातः exactly कः अर्थः? निपाताः इत्युक्ते केचन शब्दाः निपाताः इति कथ्यन्ते. तत्र कः अर्थः चेत् प्रायशः यत्र यत्र शब्दानां व्युत्पत्तिं दर्शयितुं न शक्यते तादृशाः शब्दाः निपाताः इति कथ्यन्ते क्वचित्. सर्वाणि अव्ययानि निपातानि भवन्ति. प्रायशः आम्. अस्तु महोदय, अस्तु. धन्यवादः. all that विवचनं प्रगृह्यं विकल्पेन नित्यम्. आम्. तत्र हरि एतौ एव, तत्र विकल्पेन अपरं रूपं नास्ति, नित्यं भवति. आम्, प्रगृह्यसंज्ञा. अत्र एकं स्मर्तव्यम्, अत्र सर्वत्र अपि नित्यमेव भवति. अत्र सम्बुद्धो शाकल्यस्य तमनर्षि इतः आरभ्य एव तत्र विकल्पकार्यं भवति. अत्र शाकल्यस्य इति अस्ति. तावत्पर्यन्तं सर्वाणि कार्याणि तत्र नित्यं भवन्ति. एकवारं मूलपाठं वयं पश्यामः. अस्तु, दूरात् हुते च इत्येतावत्पर्यन्तं वयं दृष्टवन्तः. इदानीं पृथक्प्रगृह्य अचिनित्यम्. अत्र एते नाम अत्र पृथक्प्रगृह्याः इति अर्थः. अत्र पृथाः प्रगृह्याः इति एते. अत्र एते अचि प्रकृत्या स्युः. अत्र एते पृथाः प्रगृह्याः अचि परे प्रकृत्या भवन्ति. उदाहरणम् आगच्छ कृष्णा अत्र गौश्चरति इति उदाहरणम्. एकमेव उदाहरणम् अत्र दत्तं. तद्वदेव अपरं सूत्रं तत्र ईदुदे द्विवचनं प्रगृह्यं. तत्र पश्यामः चेत् ततः पूर्वं दूरात् हुते च तदपि पश्यामः. अत्र दूरात् सम्बोधने वाक्यस्य टेः प्लुतो वा. अत्र दूरात् सम्बोधने वाक्यस्य टेः प्लुतो. Just added all the anuvritti words and made it as a vyakya. But
अस्माभिः विस्तरेण दृष्टं तत्र यत्र यत्र सम्बोधने दूरात् वाक्यं प्रयुज्यते तत्र टेः प्लुतः भवति तद्वत् प्लुतप्रगृह्याः अचिनित्यं तदपि दृष्टम् अनन्तरम् ईदुदे द्विवचनं प्रगृह्यं तत्र ईदुदेदन्तं द्विवचनं प्रगृह्यं स्यात् अत्र यस्य रूपस्य अन्ते ईकारः वा ऊकारः वा एकारः वा दृश्यते तद्रूपं यदि द्विवचनं भवति द्विवचने भवति तथा तद्रूपं प्रगृह्यं भवति इति अर्थः यदि प्रगृह्यं भवति तर्हि तत्र सन्धिः न भवति तेन हरि एतौ विष्णु इमौ गङ्गे अमु एवम् एतानि उदाहरणानि दृश्यन्ते पुनः अदसो मात् अस्मात् परौ ईदूतौ प्रगृह्यौ स्तः मात् परौ ईदूतौ प्रगृह्यौ स्तः अत्र उदाहरणम् अमि ईशाः रामकृष्णौ अमु आसाते अत्र मात् किमर्थमस्ति चेत् अमुके अत्र इत्यत्र प्रगृह्यसंज्ञा न भवति इति सूचयितुं तत्र मात् अस्ति तद्वदेव चादयो सत्त्वे एतद् अस्माभिः पूर्वमेव दृष्टम् अत्र अद्रव्यार्थाः चादयः निपाताः भवन्ति इत्यपि दृष्टं पुनः प्रादयः तत्रापि एते अपि तथा यथा चादिनां निपातसंज्ञा भवति तथा प्रादिनामपि निपातसंज्ञा भवति इति एतत् सूत्रद्वयम् अस्माभिः पूर्वमेव दृष्टम् इदानीं निपात एकाजनाङ् इत्यत्र एकः अच् निपातः आङ् वर्जः प्रगृह्यः स्यात् निपातः सः निपातः तत्र एकः एव अच् वर्णः भवेत् पुनः आङ् वर्जः आङ् वर्जयित्वा यः निपातः अस्ति सः निपातः प्रगृह्यः भवति उदाहरणम् इ इन्द्रः उ उमेशः इत्येवं पुनः वाक्यस्मरणयोः अङित् आ भवति इत्युक्ते आ तथा आङ् रूपद्वयमस्ति इति दृष्टं तत्र अङित् इत्युक्ते केवल आकारस्य अर्थद्वयं भवितुमर्हति वाक्यार्थे तथा स्मरणार्थे तयोः अर्थयोः तत्र प्रगृह्य संज्ञा भवति तत्र उदाहरणम् आ एवं नु मन्यसे आ एवं किल तत् पुनः अन्यत्र यत्र यत्र आङ् रूपं भवति इत्युक्ते ङित् रूपं यत्र भवति तत्र अवश्यं सन्धिः भवति तत्र प्रगृह्य संज्ञा न भवति तेन आ ईषदुष्णम् इत्यत्र ओष्णम् इति रूपम् एतावत्पर्यन्तं दृष्टम् अस्माभिः अग्रे ओत् इति एकं सूत्रं तत्र ओदन्तः निपातः प्रगृह्यः स्यात् अहो ईशाः इति उदाहरणं यत्र निपातस्य अन्ते ओकारः दृश्यते सः निपातः अपि प्रगृह्यः भवति तेन सन्धिः न भवति अतः अहो ईशाः इत्यत्र सन्धिः न भवति पुनः सम्बुद्धौ शाकल्यस्य तावनार्षे इत्यत्र सम्बुद्धिनिमित्तकः ओकारः वा प्रगृह्यः अवैदिके इतौ परे अवैदिके प्रयोगे सम्बुद्धिनिमित्तकः ओकारः सः ओकारः प्रगृह्यः वा भवति इत्युक्ते विकल्पेन अत्र शाकल्यः अस्ति इति कारणेन विकल्पेन प्रगृह्य संज्ञा भवति अतः सम्बुद्धि रूपे यत्र ओकारः अस्ति तस्य ओकारस्य प्रगृह्य संज्ञा भवति इति अर्थः अत्र उदाहरणं विष्णु इति विष्ण इति विष्णविति एवं रूपत्रयं तत्र भवितुम् अर्हति अस्तु अनेन अत्र पाठः समाप्यते अग्रिमपाठे वयं अन्यानि कानिचन सूत्राणि वयं पठामः so now the question is we are at the end of the ach prakaranam so now we are almost going to complete the ach prakaranam and we have not done any forum exercises or anything so maybe you can think and let me know what we can do here like shall we take unit test like we did for sanya prakaranam like we'll take few sutrams and we'll do the unit test or along with the unit test can we also plan to complete few forum exercises
So this is something we can think about it, and we can even discuss about this in our Telegram group actually. Because there are a lot of sutrams we studied. It's basically double of the Sanya sutrams, I think, that we have studied in the Ach Prakaranam. And it's a little complicated if you study only once. It needs some revision now. You can think and let me know. Can we have some revision, like a 5 or 10 sutrams, and we'll go for one revision and along with the forum exercises. You can let me know your feedback. So we have seen other remaining 4 Pragrahya Sutrams: Adasomat, Nipata Ekajana, Oath, Sambuddho, Shakalise, Tavanarshe. So here out of these first 3, from only the Sambuddho, Shakalise, Tavanarshe, only there the Vikalpa Vidhanam happens, but till there everywhere it is Nitya Pragrahya Sanya, that we need to remember. Agrima Kakshayam Vayam Avasishtani Sutrani Kanachana Pashyamaha. अस्तु, धन्यवादः। वयम् अग्रिमकक्षायां मिलिष्यामः।